देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्यारो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः तमेव सर्वं कल्पितं ब्रह्मासि तं साक्षादात्मादिनित्यं श्रुतमस्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवादातारम् अवानुजानमोशिषम् अवपश्चात्तात् अवप्रस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवहारात् सर्वतो मां वायि वायि तन्त्रात् त्वमाङ्गय त्वन्निमया त्वमाङ्गमयस्तं ब्रह्मया त्वं सच्चिदानन्दादियोगि तद्भक्तिं ब्रह्मासि तं ज्ञानमयोगि ज्ञानयोगि सर्वं तत्तो जायते सर्वं तत्तो शिष्यति सर्वं देवेशति सर्वं प्रतीति तं भूमिरापो नलो निलोढवः ॐ चत्वारि वा प्रदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शत्रुत्रयात्मकः स्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्तं विश्वस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुष्यं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरो पूर्वमुच्चार्य वर्णादें तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतद्गोमनुस्वरूपम् अकारो मत्पूर्वरूपम् अकारो मध्यमरूपम् अनुस्यारान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकर्षिः निःसृत् गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि एकदन्तं चतुर्हस्तं भाषमं कृशधारिणम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् एवं जायति यो नित्यं स योगी योगिनां वरः नमः प्रभदवते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवर्धमूर्तये नमो नमः बोलो गजानन अपापो भवति आर्तकाममोक्षं च विन्दति इदमतरशीर्षं वशिष्यानि देहं यो होति मोहाज्यासति सपापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमपि सिञ्चति सवाङ्गी भवति चतुस्रामनुसञ्जपति सविद्यावान् भवति ब्रह्माद्या शरणं विद्यात् न बिभेति गजाननेति यो दूर्वान् कुरयेति स वै श्रवणोपमो भवति यो नाजेन्येति सैषवान् भवति समेधावान् भवति यो मोदकहस्तेनेति सवाञ्छितफलान् भवति यस्साज्यस्तमिद्भिर्येति स्तवागं सस्तनोभिः क्षेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्रस्य वा स्वस्ति न पूषा विश्ववेदाः स्वस्ति न स्यारो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः अरे నాకు ఆనంద మీరా మీకు మీకు మీ ఛానల్ కదా మీకు
మీకు ఏమైనా చలిలోకి మీకు హరీష్ తినే కొద్ది బగే అరే బజ్జీలు వండించినప్పుడు తీసుకోకు మీకు అన్నం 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 మీకు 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 అన్నం మీకమ్మా जोर से बोलो, जोर से बोलो। అన్నం కావాలా అన్నం మీకు నిన్నే అడుగుతా ఇప్పుడు. హాయ్. వంటలు చాలా బాగున్నాయి. ఆ, ప్రతి ఐటమ్ చాలా బాగుంది. ఇది దత్తుని ప్రసాదం కదా. ప్రసాదం కాబట్టి ఇంకా రుచిగా ఉన్నాయి. ఆ. మరి మీరు ఏం విస్తరంతా ఖాళీ ఉన్నదిగా, మరి ఏంది మీరు ఏం తింటున్నారు ఏంది? ప్రసాదం బయట పడేయాలని ఆ. ఈ విధంగా అందరూ ఓకే. దత్త ప్రసాదం బాగుంది. ప్రసాదం చాలా బాగుంది. ఓకే. రైట్. పోయి ఊడే మొత్తం వస్తున్నాడు ఏమో అనుకుంటే మాట్లాడలే కానీ మానవ ఏం చేస్తాడు ఏం చేస్తాడు చేసేదేమి